श्रीगुरुभ्यो नमः। हरिः ओं। नेत्रादिमयः केतवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मत्सूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, वज्रनाय नमः, अनिरुद्धाय नमः, पुरुषाक्तवाय नमः, दक्षिणाय नरसिंहस्ताय ज्ञानद्रव्याय नमः, हरे नमः। श्रीकृष्ण श्रीकृष्णब्रह्मणे नमः। विष्णुनवद्वसाचाः एते ब्रह्मालकाः एते समर्दं ब्रह्मक्रमसमारभेतम्। ओं भोः ओं भुवः ओं शिवः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं दच्छविद्वरेण्यं भर्गो देवस्तीमहि धियो यो नः प्रचोदयात्। ओं आपोद्यतीरसमुद्रं ब्रह्मभर्गवस्वरम्। श्री भगवताग्नेय भगवत्रीत्रन्दवे शोभने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय रोर्धमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भट्टवर्षे भट्टखण्डे मेरोः दक्षिणदिग्भागे द्वितीयस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लवनाम संवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं मन विदेशविशिष्टायाम् अस्यां शुभदितो श्रीमानस्य गोत्रस्नान्विस्य गौतमशिवत्रस्य गोपालशरणं सत्यवदनस्य यामिनीनान्यस्य धामिनीनां सहकुटुम्बानां गौतमशिवत्रस्य अमृतामाचरणस्य लक्ष्मीनन्दमानं सहकुटुम्बानां गौतमशिवत्रस्य कृष्णमाचरणस्य सूर्यमणिनान्यस्य ऐश्वर्यानान्यस्य हेमन्तान्यस्य सहकुटुम्बानां ब्रह्मशिवत्रस्य अमृतानान्यस्य कल्याणनान्यस्य अक्षितलक्ष्मीनान्यस्य द्वितीयानां सहकुटुम्बानां जनार्दनभद्रस्य अशोकचार्यनान्यस्य लक्ष्मीबाईनान्यस्य विदुरकुमारनान्यस्य नवज्योतिनान्यस्य कार्तिकेयनान्यस्य भानुप्रियानान्यस्य स्वातिनान्यस्य सहकुटुम्बानां सुवर्णसुभद्रस्य चन्द्रमूर्तिनान्यस्य वैशालीनान्यस्य सहकुटुम्बानां पालफलगोत्रस्य वेङ्कटरमणायणान्यस्य श्रीदेवीनान्यस्य साईमनस्विनान्यस्य साईमनोजनान्यस्य सहकुटुम्बानां शिरसारगोत्रस्य नारायणान्यस्य अन्नपूर्णान्यस्य विशाखयान्यस्य कृष्णादयानन्यस्य सहकुटुम्बानां पालफलगोत्रस्य कृष्णारेड्डन्यस्य उमानन्यस्य सायुरेड्डन्यस्य सहकुटुम्बानां शरदनस्य सुप्रियानान्यस्य लीलानान्यस्य भगवान् रेड्डन्यस्य शोभानान्यस्य सहकुटुम्बानां कुरुद्रगोत्रस्य हर्षवर्धनरेड्डन्यस्य मनीषानान्यस्य नरसिंहरेड्डन्यस्य इन्दुमतिनान्यस्य सहकुटुम्बानां साङ्ख्यादिगोत्रस्य श्रीशरणान्यस्य विजयलक्ष्मणान्यस्य दीगानान्यस्य सहकुटुम्बानां विजयलक्ष्मणान्यस्य श्रीकान्तान्यस्य अनुजानान्यस्य वर्णिकानान्यस्य वीणानान्यस्य रञ्जनान्यस्य सहस्रान्यस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनान्यस्य सोनीनान्यस्य विकासनान्यस्य अभिषेकान्यस्य सहकुटुम्बानां चिरकुणगोत्रस्य महिपाल रेड्डन्यस्य मंजुलानान्यस्य यशवन्तरेड्डन्यस्य कुलकर्णन्यस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचरणान्यस्य जादवनान्यस्य कृष्णानान्यस्य भारतीवेङ्कटान्यस्य सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणान्यस्य लक्ष्मीनान्यस्य सहकुटुम्बानां अवोधशिवगोत्रस्य वंशीकृष्णानन्यस्य विमलानां सहकुटुम्बानां वैद्युतमार्गोत्रस्य जयकुमारनान्यस्य कल्याणनान्यस्य विष्णुमल्लिकानान्यस्य युवान्सूर्यानां सहकुटुम्बानां विवृचितगोत्रस्य विकासनान्यस्य पावनेनान्यस्य लक्ष्मीश्रीनान्यस्य वैभवनान्यस्य सहकुटुम्बानां अक्षत्रगोत्रस्य भानुशङ्करनारायणस्य अनितानारायणान्यस्य रवि आनन्दनारायणान्यस्य अनीशानारायणान्यस्य सहकुटुम्बानां नीलपालगोत्रस्य मल्लेशनान्यस्य नागमणिनान्यस्य परमेश्वरन् साहित्यानान्यस्य माधवनं जयकुटुम्बानां विपरगोत्रस्य नागवेङ्कटसन्दीपनान्यस्य मौलिकानान्यस्य
ज्ञानचैतन्यस्य वेङ्कटरमणस्य श्यामलानन्दस्य सहकुटुम्बानां चनकुलगोत्रस्य नरेशनन्दस्य नागरानन्दस्य मनेश्वरन् सात्विकनन्दस्य मण्डुकनन्दस्य मनन्मनन्दस्य सहकुटुम्बानां पैडिपालगोत्रस्य बाबुरानन्दस्य शिवकुमारनन्दस्य कृष्णकिरणनन्दस्य विनयकार्तिकनं द्वितीयमदनन्दस्य कियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां पश्चिमगोत्रस्य सत्यनारायण चन्द्रकानन्दस्य नवीनकुमारनन्दस्य सुनीतनन्दस्य सहस्रानन्दस्य लक्ष्मीनानन्दस्य सहकुटुम्बानां यानकुलगोत्रस्य मोहन रेड्डिनन्दस्य वाणिनन्दस्य ऋषिकेश रेड्डिनन्दस्य सहकुटुम्बानां रघुनाथगोत्रस्य वेणुगोपाल रेड्डिनन्दस्य उमादेवनन्दस्य हर्षवर्धन रेड्डिनन्दस्य हरिवर्धन रेड्डिनन्दस्य सहकुटुम्बानां पशुपतिनन्दगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरजितनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणनन्दस्य सहकुटुम्बानां भारतगोत्रस्य पनिरानन्दस्य शेषनन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य सतीशगौडनन्दस्य सुचरितानन्दस्य आदित्यगौडनन्दस्य ऋतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य राव्यानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभोजनमनन्दस्य स्वरूपिणन्दस्य साहित्यगौडनन्दस्य संगीतानन्द सहकुटुम्बानां जगदावरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनन्दस्य सहकुटुम्बानां रावणगोत्रस्य सन्दीपनन्दस्य श्रावणीनन्दस्य श्रेयांसानन्दस्य सहकुटुम्बानां भास्वन्दब्रह्मशेखरस्य नागराजनन्दस्य श्रीधरनन्दस्य शिवकुमारनन्दस्य अगंख्यानन्दस्य सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनन्दस्य वक्लदेवीनन्दस्य पृथ्वीनन्दस्य सुष्मानन्दस्य निर्विनन्दस्य सहकुटुम्बानां పెద్దని చేస్తాను పెద్దని దగ్గర ఉన్నాయి దీపాలు ఇక్కడ ఉన్నాయి పెట్టి నాగస్య గోత్రస్య శాంతిస్వరూపాత్రానందస్య కవాలీనందస్య అయానందస్య अय्यानन्दस्य सहकुटुम्बानां विष्णुकुलगोत्रस्य ईश्वरानन्दस्य सत्यवतीनन्दस्य लोकेशानन्दस्य नन्दितानन्दस्य गुरुचरणनन्दस्य महिरानन्दस्य किशोरानन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य निधुनन्दस्य निजश्रीनन्दस्य सहकुटुम्बानां मातृगोत्रस्य सूर्यनारायणगोत्रनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य प्रत्यक्षानन्दस्य साईरक्षितानन्दस्य सहकुटुम्बानां उप्पनेरगोत्रस्य शिवशङ्करेड्डिनन्दस्य जोषानन्दस्य साईष्ठानन्दस्य अभिनवनन्दस्य सहकुटुम्बानां जिलगरगोत्रस्य मोहन कुमारनन्दस्य पद्मावती किरणमयनन्दस्य सान्विनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य इप्सितानन्दस्य जयरावणनन्दस्य सहकुटुम्बानां दक्षिणमहामण्डलगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजनन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सहकुटुम्बानां
मार्कण्डेयगोत्रस्य अच्युतरामस्य सुवर्णानन्दस्य संहितानन्दस्य चरितानन्द सहकुटुम्बानां दक्षिण महामनिगोत्रस्य शंकरनामस्य लक्ष्मीदेवीनामस्य मनोहरनामस्य भानुतेजनामस्य मिहिरानामस्य गौतमनाम सहकुटुम्बानां भारतरसगोत्रस्य सांबशिवदीपकनामस्य शैलजानामस्य श्राव्यानां श्रुतीनां प्रभादेवीनां सहकुटुम्बानां वरिष्ठमहाश्वरस्य सायदिनेश्वरस्य श्रावणनामस्य श्रीहानां सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनरावनामस्य रेणुकानामस्य साईप्रीक्षानामस्य प्रीतीनां सहकुटुम्बानां चन्द्रप्रभुगोत्रस्य सन्तोषकुमारनामस्य वेदनामस्य वेङ्कटम्मानां सहकुटुम्बानां गौतमसूत्रस्य पट्टाभिरामाचरणनामस्य माधवेनां सहकुटुम्बानां भार्गवसूत्रस्य रविचन्द्रनामस्य रामानुजनां सहकुटुम्बानां आत्रेयगोत्रस्य एयं वंशनामस्य लक्ष्मीदिव्यास्य लक्ष्मीवृक्षाणां सहकुटुम्बानां लूलाडगोत्रस्य रवीन्द्रनाथं सुभाषं निहारकरणं च कार्तिकरणं नामसुपर्णस्य नागलक्ष्मणं सहकुटुम्बानां कश्यपऋषिगोत्रस्य विशानं सहकुटुम्बानां कश्यपऋषिगोत्रस्य प्रवीणकुमारनामस्य कुमारनामस्य ऋतज्ञानस्य मानसनं सहकुटुम्बानां मुत्यम्मडिगोत्रस्य सरोजिनीबाईनामस्य भाग्यनामस्य श्रीनिवासनामस्य कवितानामस्य सहकुटुम्बानां मुत्यम्बेडगोत्रस्य सरोजिनीबाईनामस्य भाग्यनामस्य श्रीनिवासनामस्य कवितानां सिद्धार्थानां सहस्राणां सहकुटुम्बानां सौरादिगोत्रस्य इन्द्राबाईनामस्य मोहन शिवकुमार रामस्य श्रुतिनामस्य अभिषेकनां सहकुटुम्बानां सौरादिगोत्रस्य मुनिगोत्रस्य राजेन्द्रनामस्य निर्मलानामस्य विदेशं प्रदेशं सहकुटुम्बानां पुरसरगोत्रस्य अभिषेकनामस्य रेणुकानामस्य अजयत्रीनामस्य रयान्शां सहकुटुम्बानां भारद्वाजगोत्रस्य सतुषं तुमानस्य विनायकनां सहकुटुम्बानां भारद्वाजगोत्रस्य सतुषं तुमानस्य विनायकनां सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनामस्य महेश्वरनामस्य अक्षित्रं महाराष्ट्रं सहकुटुम्बानां सोलगोत्रस्य विश्वनाथ प्रतापयादवनामस्य विश्वनाथ प्रतापयादवनामस्य सदनानामस्य श्रेयांशयादवनामस्य नितीक्षयादवनामस्य सहकुटुम्बानां सोलगोत्रस्य पशुनेटगोत्रस्य अशोककुमारनामस्य शारदानामस्य हरीशनामस्य विक्टोरियानामस्य दियानामस्य निग्धानामस्य निग्धानामस्य सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णनामस्य मञ्जनानामस्य नीरजानामस्य तेजस्विनामस्य वेदस्विनामस्य देवांशनामस्य सहकुटुम्बानां वडगुरुक्षेत्रस्य सत्यवतीनामस्य मणिकुमारनामस्य श्रीगौरनामस्य निष्कानामस्य अर्जुननामस्य पार्थसारथनामस्य रमेशवादिनामस्य श्रीरामनामस्य सहकुटुम्बानां दुर्गप्रगोत्रस्य दयानन्दयादवनामस्य वरलक्ष्मीनामस्य वामे सुनन्दानामस्य नागराजु यादवनामस्य सहकुटुम्बानां कुलमालगोत्रस्य रोशन्नामस्य हिन्दूनामस्य अक्षतानामस्य निष्ठानां सहकुटुम्बानां कन्नुकुलगोत्रस्य साईकिरणामस्य प्रतिभानामस्य षण्मुखनन्दानां सहकुटुम्बानां पूजलगोत्रस्य नरसिंहानामस्य विजयलक्ष्मीनामस्य चन्द्रशेखरनामस्य लतानामस्य गीतस्य
सहकुटुम्बानां भूषणगोत्रस्य गीतश्रीनाम्यस्य राजनाम्यस्य चन्द्रहासनाम्यस्य प्रान्तवनं सहकुटुम्बानां बालगोत्रस्य रतनबाल्डनाम्यस्य सञ्जयनाम्यस्य ऐश्वर्यानाम्यस्य हर्षितानाम्यस्य कार्तिकेयराजनं सहकुटुम्बानां जमलग्निगोत्रस्य शङ्कररावनाम्यस्य शोभारावनाम्यस्य शोभारावनस्य शिवकुमारनाम्यस्य राधिकानाम्यस्य गायत्रीनाम्यस्य महेशन्द्रियाणां सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयराम गौरनाम्यस्य राणीनाम्यस्य अरुणकुमारनाम्यस्य निकितानाम्यस्य हर्षवर्धनाम्यस्य सहकुटुम्बानां चंद्रपालगोत्रस्य हरिप्रसादरेड्डम्यस्य ज्योतिनाम्यस्य जितेन्द्र प्रसादरेड्डम्यस्य विनीतप्रसादरेड्डं सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारनाम्यस्य लतादेवीनाम्यस्य रुद्रानाम्यस्य आर्यनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगौर्णाम्यस्य काव्यानाम्यस्य प्रणमेनाम्यस्य यशस्विनं सहकुटुम्बानां मारुट्लगोत्रस्य हनुमन्तरावनाम्यस्य लक्ष्मीनाम्यस्य पार्थनाम्यस्य स्वातिनाम्यस्य रुक्मिणीनाम्यस्य आदित्यनाम्यस्य सहकुटुम्बानां सनातनगोत्रस्य रघुचारिणाम्यस्य लावण्यानाम्यस्य दीपकनाम्यस्य पवननाम्यस्य चन्दुचारिणाम्यस्य सहकुटुम्बानां सनातनगोत्रस्य लोकश्रीनाम्यस्य अरुणनाम्यस्य विनरनाम्यस्य इन्नरानाम्यस्य जयमानाम्यस्य सहकुटुम्बानां पुनर्नवद्रस्य कोटीश्वररावणस्य शेषकुमारनाम्यस्य वेङ्कटसायिनाम्यस्य हर्षितानाम्यस्य सहकुटुम्बानां गार्गीगोत्रस्य सञ्जयरावणस्य रविनाम्यस्य भास्करनां सहकुटुम्बानां पालकायगोत्रस्य सोमयानाम्यस्य रूपादेवीनाम्यस्य शरण्यानाम्यस्य लिप्तीशनं विघ्नेशनं सहकुटुम्बानां शिवगोत्रस्य सायकिरणाम्यस्य हेमलतानाम्यस्य शरदानाम्यस्य वर्धनं सहकुटुम्बानां उदरपालगोत्रस्य सुधाकरणाम्यस्य सर्वदानाम्यस्य वंशीकृष्णानाम्यस्य हरिदिव्यानाम्यस्य स्वरादेवीनाम्यस्य मयूरकानाम्यस्य सहकुटुम्बानां टङ्कुटोरिगोत्रस्य वरुणकुमारिणाम्यस्य पुष्पानाम्यस्य कर्मिहानाम्यस्य मदन मोहन रेड्डिनाम्यस्य गोलक्ष्मीदेवीनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रं गौर्णाम्यस्य राजेश्वरीनाम्यस्य हर्षवर्धनाम्यस्य सहकुटुम्बानां सनातनगोत्रस्य विद्याधरनाम्यस्य प्रियदर्शनाम्यस्य प्रियदर्शनाम्यस्य शोभारावणस्य सहकुटुम्बानां मधुनगोत्रस्य रामभूपालनाम्यस्य श्रावणीनाम्यस्य गोवर्धनरेड्डनाम्यस्य विजयलक्ष्मीनाम्यस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनाम्यस्य वाणीश्रीनाम्यस्य वेदनाम्यस्य प्रत्युषनाम्यस्य सहकुटुम्बानां कुमारगोत्रस्य अच्युतरेड्डनाम्यस्य पद्मनाम्यस्य राजेशरेड्डनाम्यस्य अमृतानाम्यस्य सहकुटुम्बानां बालगोत्रस्य रविशङ्करनाम्यस्य रजनीनाम्यस्य उमामहेश्वरनाम्यस्य विजयलक्ष्मीनाम्यस्य सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनाम्यस्य निर्मलानाम्यस्य अभिजितनाम्यस्य सहकुटुम्बानां भारतगोत्रस्य मधुनारायणनाम्यस्य निखिलानाम्यस्य सहकुटुम्बानां काशपथगोत्रस्य रमादेवीनाम्यस्य मनोजनाम्यस्य सूर्यरावनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहरभास्कर पल्लवशर्मनाम्यस्य मीनाक्षीदेवीनाम्यस्य तेजस्विनां सहकुटुम्बानां टङ्कुटोलिगोत्रस्य सन्तोषरेड्डिनाम्यस्य जयश्रीनाम्यस्य हंसरेड्डनाम्यस्य अजयरेड्डनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य हिन्दुगोत्रनाम्यस्य साईज्योतिनाम्यस्य दीपांशोनाम्यस्य नक्षत्रनाम्यस्य सावित्रीनाम्यस्य सहकुटुम्बानां मुनगोलगोत्रस्य वीरप्रवीणरेड्डनाम्यस्य चैतन्यनाम्यस्य आरुष्टाम्यस्य निर्वाणनाम्यस्य सहकुटुम्बानां शिवगोत्रस्य अनिलकुमारनाम्यस्य स्टेल्लानाम्यस्य सूर्यकुमारनाम्यस्य कार्तिकेयनाम्यस्य सहकुटुम्बानां नागेन्द्रमहाश्वरस्य अजितकुमारनाम्यस्य मनैशानाम्यस्य रेणुकानाम्यस्य धीरनाम्यस्य
ध्रुवनाम्यस्य गौतमकुमारनाम्यस्य सह कुटुम्बानां गौतमपुत्रस्य हरिकुमारनाम्यस्य सौजन्यनाम्यस्य वेङ्कटनागरदेशनाम्यस्य सह कुटुम्बानां सूर्यकुटुम्बस्य राजेन्द्रनाम्यस्य सुरेखानाम्यस्य शिवरामकृष्णप्रसादनाम्यस्य बालाजीप्रसादनाम्यस्य कलावतीनाम्यस्य सह कुटुम्बानां अनन्यभद्रस्य वीरवैखत्तिनारायणनाम्यस्य वाणीनाम्यस्य रजन्वर्मानाम्यस्य लक्ष्मीश्वतीनाम्यस्य अय्यान्नाम्यस्य ऋषीनाम्यस्य सह कुटुम्बानां वसिष्ठभद्रस्य वेङ्कटसोमराजनाम्यस्य शिल्पानाम्यस्य धियानाम्यस्य अर्जुननाम्यस्य सह कुटुम्बानां श्रीवत्सलभद्रस्य जगन्मोहनरावनाम्यस्य भावनानाम्यस्य साईमानसनाम्यस्य भारतीनां सह कुटुम्बानां राजनारायणभद्रस्य श्रीकल्याणनाम्यस्य सुधारणाम्यस्य श्रीवैष्णवनां सह कुटुम्बानां रैनालभद्रस्य अश्विनीनाम्यस्य पावनानाम्यस्य ईडारेड्डंस्य रेयनशेट्टं सह कुटुम्बानां पेसरभद्रस्य राकेशं सह कुटुम्बानां कुणालभद्रस्य दुर्गाप्रसादं सुब्रह्मण्यं यशवन्तस्य साईकुमारस्य शाम्वी गौरप्रियां सह कुटुम्बानां वर्मसभद्रस्य अग्निमित्रानाम्यस्य श्रुतिनाम्यस्य आरिष्टानाम्यस्य ज्ञानेश्वरनाम्यस्य रत्नमालानाम्यस्य सह कुटुम्बानां परिकिगोत्रस्य अरुणकुमारनाम्यस्य बबीतानाम्यस्य गुणाजनाम्यस्य गुणवर्धनाम्यस्य सह कुटुम्बानां परिकिगोत्रस्य अनिलकुमारनाम्यस्य सत्यस्वप्नानाम्यस्य सुदीक्षानाम्यस्य सुदीक्षानाम्यस्य सुवंशिकानाम्यस्य इन्द्रकलानाम्यस्य सह कुटुम्बानां चरकुटभद्रस्य मोहनरेड्डनाम्यस्य सीतानाम्यस्य शैलवनेत्रनाम्यस्य श्रीलक्ष्मणानाम्यस्य राजारेड्डनाम्यस्य सह कुटुम्बानां कमण्डलभद्रस्य गङ्गैवर्णनाम्यस्य मङ्गम्मानाम्यस्य साईरामवर्णनाम्यस्य लतीनाम्यस्य सह कुटुम्बानां वेङ्कटलभद्रस्य वेङ्कटगुरुचरङ्कार्तिकनाम्यस्य मधुरिमानाम्यस्य महालक्ष्मी साईधृतिनाम्यस्य श्रीनिवासरावनाम्यस्य सत्यवतीनां सह कुटुम्बानां गाभीरभद्रस्य राजनाम्यस्य संयमनाम्यस्य कृष्णानाम्यस्य गङ्गावनेनाम्यस्य श्रीकान्ताम्यस्य मुरळीनाम्यस्य ज्योत्स्नानाम्यस्य सह कुटुम्बानां शशिकामभद्रस्य राधाकृष्णानाम्यस्य मतानाम्यस्य दीपकनाम्यस्य वैशरणस्य वेङ्कटरमणस्य लीलानाम्यस्य सह कुटुम्बानां पशुरेड्भद्रस्य श्रीकान्ताम्यस्य मतानाम्यस्य हरियाणाम्यस्य मुकुन्दनाम्यस्य अनुराधानाम्यस्य सह कुटुम्बानां कौण्डिन्यशब्दस्य श्रीनिवासनाम्यस्य कृष्णकुमारनाम्यस्य ऋषिकेशनाम्यस्य श्रीलक्ष्मीनाम्यस्य नवीननाम्यस्य अभिज्ञानाम्यस्य सह कुटुम्बानां जयचन्द्रभद्रस्य चन्द्रशेखररेड्डनाम्यस्य माधवनाम्यस्य साईकृष्णरेड्डनाम्यस्य वज्रम्मनाम्यस्य सह कुटुम्बानां पालाजीगरभद्रस्य प्रलयनाम्यस्य हेमलतानाम्यस्य विद्यार्थसचित्रानाम्यस्य भार्गवीनाम्यस्य चारुभाषणाम्यस्य सूर्यरेड्डनाम्यस्य सह कुटुम्बानां कौण्डिन्यस्पदस्य श्रीधरगौणाम्यस्य रवितानाम्यस्य हर्षवर्धनाम्यस्य परिणयाम्यस्य सह कुटुम्बानां विरचन्द्रभद्रस्य प्रभाकररेड्डनाम्यस्य वाणीश्रीनाम्यस्य नाग ईश्वरेड्डनाम्यस्य सह कुटुम्बानां कौण्डिन्यमुनिभद्रस्य नरसिंहानाम्यस्य सुमित्रानाम्यस्य लक्ष्मीपतिनाम्यस्य गीतानाम्यस्य वेदानाम्यस्य आराध्यनाम्यस्य सह कुटुम्बानां
पुलिकोटपत्रस्य गड्लवेङ्कटेश्वरनाम्यस्य वेङ्कट रत्ननाम्यस्य रमेशनाम्यस्य सहकुटुम्बानां सनातनगोत्रस्य श्रीनिवासनाम्यस्य गुरुमनाम्यस्य राहुलनाम्यस्य रम्यश्रीनाम्यस्य सहकुटुम्बानां वैशल्यगोत्रस्य वेङ्कटेश्वरनाम्यस्य लक्ष्मीनाम्यस्य वेङ्कटसायचैतन्यनाम्यस्य सहकुटुम्बानां वराहलगोत्रस्य विजयकुमारनाम्यस्य नागलक्ष्मीनाम्यस्य संतोषकुमारनाम्यस्य अनुषानाम्यस्य शर्मिनाम्यस्य श्रेयानाम्यस्य साईकिरणाम्यस्य राजेश्वरनाम्यस्य पंच వద్దండు అది అవన్నీ అక్కడే అవన్నీ లేవు లేదా అయితే స్టీల్స్ అంటే తీసుకోండి नागराजुनाम्यस्य कृष्णवेलिनाम्यस्य विनीतानाम्यस्य अक्षतानाम्यस्य भ्रमराम्बानां सहकुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासानं धनलक्ष्मणाम्यस्य आयतनाम्यस्य पार्थसारथानां सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीनाम्यस्य श्रीकरानाम्यस्य धीरजनाम्यस्य रञ्जनानं सहकुटुम्बानां कन्यागोत्रस्य विजयगोपालनाम्यस्य लक्ष्मीकुमारनाम्यस्य जलचन्द्रनाम्यस्य लास्यानाम्यस्य सिद्धान्तजितेन्द्रनाम्यस्य सहकुटुम्बानां सुतेशगोत्रस्य नागभूषणनाम्यस्य मेधानाम्यस्य वीरेन्द्रनाम्यस्य सुमर्षनाम्यस्य आश्रितनाम्यस्य अनिष्टाम्यस्य आद्यानाम्यस्य ज्ञानशास्त्रस्य सहकुटुम्बानां गोत्रस्य गोत्रस्य नागभूषणनाम्यस्य हरितानाम्यस्य वीरेन्द्रनाम्यस्य सुमर्षनाम्यस्य आश्रितनाम्यस्य अनिशाम् आद्यानां सहकुटुम्बानां गोत्रस्य कुमारबाबुनाम्यस्य प्रशान्तनाम्यस्य यजुर्वेदकुमारनाम्यस्य वेङ्कट रमणानाम्यस्य आनन्दमानं सहकुटुम्बानां सन्नमगोत्रस्य मधुसूदननाम्यस्य पद्मावतीनाम्यस्य हरिप्रसादनाम्यस्य मञ्जुरानाम्यस्य गगनानाम्यस्य चन्द्रलोकन दुर्गमयन देवीशानं सहकुटुम्बानां गोत्रस्य अमरेन्द्र रेड्डिनाम्यस्य लिंगारेड्डिनाम्यस्य वसुमतीनाम्यस्य विजयभास्करनाम्यस्य हरिप्रियानाम्यस्य तन्वीरेड्डिनाम्यस्य मन्वीरेड्डिनं सहकुटुम्बानां मिलिजलगोत्रस्य किरणकुमारनाम्यस्य माधवीनाम्यस्य किरणकुमारनाम्यस्य माधवीनाम्यस्य चिन्मयायतनाम्यस्य लिंगाम्यस्य सुभद्राणां सहकुटुम्बानां हायदराबादस्य लिंगानाम्यस्य लावण्यानां सुजनं मणिहासनं सहकुटुम्बानां चण्डीश्वरगोत्रस्य विवेकानन्दनाम्यस्य लीलावल्लनाम्यस्य विक्रान्तनाम्यस्य पद्मिनीनाम्यस्य मनस्वीनाम्यस्य अंशनाम्यस्य सहकुटुम्बानां वेणुगोत्रस्य माधवेनां सहकुटुम्बानां गोत्रस्य माधवेनां सहकुटुम्बानां तलाडगोत्रस्य शेखरराम चरडितां दीक्षां सहकुटुम्बानां कपिरामहाशोत्रस्य राजेश्वरस्य पुष्पनाम्यस्य
अभिषेकनन्दस्य सिद्धिप्रियानं सह कुटुम्बानं आत्रेयवर्धस्य वेङ्कटगोपाल कृष्णवर्धनस्य सत्यबालसुन्दरस्य वेङ्कटेश्वरस्त्रां सुवर्णस्य लीलाहरिप्रियानन्दः कुटुम्बानं मार्कण्डेयवर्धनस्य श्रीनिवासनन्दस्य मालतनन्दस्य लक्ष्मीकानन्दस्य विद्येशन ऋतुकानन्दः कुटुम्बानं अश्विनवर्धनस्य साईनाथनन्दस्य माधवनन्दस्य सहकुटुम्बानकलानन्दस्य धर्मेन्द्रनन्दस्य शोभानन्दस्य हर्षद्रनन्दस्य राधिकानन्दः कुटुम्बानं पैडपार्वतस्य कलसाई कृष्णवेङ्कटनन्दस्य रमणानन्दस्य दुर्गालक्ष्मीनन्दस्य मणिकण्ठनन्दस्य नागलक्ष्मीनन्दः कुटुम्बानं बालकोटक्षत्रस्य विजयकृष्णनन्दस्य ललितानन्दः कुटुम्बानं काशीपुरस्य काश्यपशुपत्रस्य पट्टाभिरामरावनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यरामनन्दस्य सहकुटुम्बानं प्रेमचन्द्रभद्रस्य नरसयनन्दस्य ललितानन्दस्य वरुणकुमारनन्दस्य तरुणनन्दस्य वन्दनानन्दस्य सहकुटुम्बानं लक्ष्मीन्द्रभद्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नन्द्य श्रीनन्दस्य साईचरणनन्दस्य सहकुटुम्बानं नकलभद्रस्य श्रीनिवासनन्दस्य दिव्यानन्दस्य रञ्जयनन्दस्य सहकुटुम्बं चण्डीश्वरभद्रस्य अशोकनन्दस्य प्रेमलतानन्दस्य राहुलनन्दस्य राकेशनन्दस्य श्यामलानन्दस्य निर्मलाकुमारनन्दस्य दिवाकरनन्दस्य अनितानन्दस्य सहकुटुम्बानं बसवेश्वरभद्रस्य रमेशकुमारनन्दस्य सुवर्णानन्दस्य कार्तिकनन्दस्य सहकुटुम्बानं तुम्बेदरभद्रस्य कृष्णजनन्दस्य निर्वाणस्य शुभानन्दः कुटुम्बानं आत्रेयगोत्रस्य आदित्यनन्दस्य निहारिकानन्दस्य सहकुटुम्बानं जयगोल्लगोत्रस्य श्रीधरनन्दस्य प्रसन्नलक्ष्मणस्य सन्तोषरेड्डं जयशेषं सहकुटुम्बानं सोललोदस्य महेन्द्र यादवनन्दस्य कुमारानन्दस्य स्नेहानन्दस्य साईशरणनन्दस्य मनोजनन्दस्य मल्लिकार्जुननन्दस्य वर्धनं सहकुटुम्बानं कौशिकगोत्रस्य लोककुमारनन्दस्य संगीतकुमारनन्दस्य विमानिना प्रियांशनं सहकुटुम्बानं श्रीवत्सगोत्रस्य सूर्यकुमारनन्दस्य अशोकनन्दस्य महादेव सञ्जीवनं सहकुटुम्बानं सनातनगोत्रस्य बालयन जनाभवनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य धनश्रीलक्ष्मणस्य नोमिका श्रीलक्ष्मणं सहकुटुम्बं वेदसोदस्य वेदरसवदस्य रामकृष्णनन्दस्य श्रीधरलक्ष्मणस्य श्रीलक्ष्मणस्य अन्नपूर्णानन्द सहकुटुम्बानं वेङ्कटस्वामिनन्दस्य अग्रवादनन्दस्य नित्यश्रीनन्दस्य आदित्यनन्दस्य संयमानन्दस्य एकपानन्दस्य सहकुटुम्बानं अनन्तशिवदस्य रतननन्दस्य राजेश्वरनन्दस्य सहकुटुम्बानं अक्षितरवदस्य नरसिंहरावनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य लक्ष्मीनन्दस्य साईशारदानन्दस्य सहकुटुम्बानं सनातनगोत्रस्य बालयानन्दस्य जनाभवनन्दस्य आनन्दनन्दस्य सौजन्यानन्दस्य नमश्रीलक्ष्मीनन्दस्य नवमिका श्रीलक्ष्मीनन्दस्य सहकुटुम्बानं वेङ्कटेश्वरभद्रस्य वेङ्कटरेड्डनन्दस्य श्रीदेवीनन्दस्य अन्वितानन्दस्य सहकुटुम्बानं वेङ्कटभद्रस्य राघवेश्वरनन्दस्य रमादेवीनन्दस्य परमेश्वरानन्दस्य दयादेवीनन्दस्य अन्नाचार्यनन्दस्य सहकुटुम्बानं ब्रह्मचक्रवर्धस्य विष्णुमाधवानन्दस्य मोहिनीनन्दनन्दस्य नित्यसाईश्वरनन्दस्य जैत्रसाईश्वरनन्दस्य श्रीनिवासनन्दस्य इंद्रनन्दस्य साईकृष्णनन्दस्य अखिलानन्दस्य सहकुटुम्बानं काशीपुरस्य निखिलनन्दस्य अनुजनन्दस्य सहकुटुम्बानं बालप्रभद्रस्य
महेंद्र रेड्डी नाम से गीता नाम से शिखरेटन सहकुटुंबानां चिन्नोज्योतिष रवि नाम से राधिका नाम से अविनाश नाम से वीरस्वामी नाम से लक्ष्मी नाम सहकुटुंबानां शिवगोत्र शंकरराज नाम से शैलजा नाम से ओंकारराज शिवाजी नाम सहकुटुंबानां मुनिकलगोत्रस्य वेंकट नारायण नाम से सतीशावती नाम से यतिराज श्रीनिवास नाम से मोहन नाम सहकुटुंबानां मैडुपालगोत्रस्य कोटवीर वेंकट सत्यनारायण श्रीलक्ष्मी नाम से साई दुर्गाभूषण से वेंकटदेव सहकुटुंबानां नागेश्वर गोत्रस्य श्रीनिवास नाम स्वाति नाम से रण्या ऋषिका नाम से हरिशिका सहकुटुंब अत्याग्रह गोत्रस्य भानुप्रकाश नाम से नागरेखा नाम से योगानंद नाम से योगांशवाणी नाम से पांडुरंग नाम से भाग्यमान सहकुटुंबानां मार्कंडेय गोत्रस्य वीर वेंकट वरप्रसाद नाम से नाग जगदीश्वर नाम से लावण्य नाम से सत्यवादी नाम से सहकुटुंबानां गार्गी गोत्रस्य रामाराव नाम से उमावती नाम से सुरेश नाम से अर्चना नाम से हरीश नाम से स्वाति नाम से मनस्वी नाम से हिरण्य नाम से श्रीनिधि नाम से दिनेश नाम से सहकुटुंबानां अश्विनी गोत्रस्य रामकुमार नाम से हरिका नाम से सरोजिनी देवी सहकुटुंबानां हाँ 2 मिनट्स పెద్దాను ఇంకా సరే పెద్ద वसुदेव गोत्रस्य अरुण कुमार नाम से हरिका नाम से सरोजिनी देवी सहकुटुंबानां वरलक्ष्मी गोत्रस्य गंगाधरराव नाम से वसंत कुमार नाम से देवी सुदुक्ता नाम सहकुटुंबानां कौशिक महाराष्ट्र गोत्रस्य अमरनाथ नाम से नीलिमा नाम से नित्यानंद ऋत्विक नाम सहकुटुंबानां काश्यप गोत्रस्य लक्ष्मी कुमार नाम से सतीश नाम दुर्गाराज नाम सहकुटुंबानां सम्मदन गोत्रस्य भारदास नाम से अजिता नाम से अक्षरांत गायत्री नाम सहकुटुंबानां मार्कंडेय गोत्रस्य महेश्वर नाम से महेश्वर नाम से श्रीलता नाम से रोहित नाम सहकुटुंबानां उत्पल गोत्रस्य विश्वनाथ नाम से स्वरूप नाम से मनुप्रेम नाम से सत्ता नाम से नागेंद्र नाम से नितिन कुमार नाम सहकुटुंबानां चरुकुनाल गोत्रस्य वेंकटेश नाम से वनज नाम से विनय नाम से निखिल नाम से विकास नाम सहकुटुंबानां ब्रह्मचर्य गोत्रस्य आयनाथ नाम से परमेश्वर नाम से वेंकटाचल नाम से रोहित श्री वेंकट नाम सहकुटुंबानां भक्ति गोत्रस्य नरसिंह नाम से नवीन नाम से विजय कुमार नाम से हेमंत कुमार नाम से सहकुटुंबानां अक्षर गोत्रस्य शंकर नाम से पट्टा नाम से नवीन नाम से सहकुटुंबानां कौंडिन्य गोत्रस्य पल्लवी नाम जन्मग्न सिद्धार्थ नाम से वासना नाम से तेषां उत्तेज नाम से सर्वण नाम से हरिश नाम से हरि नाम सहकुटुंबानां कौंडिन्य गोत्रस्य प्रताप नाम से रत्न नाम से ईशान नाम से